प्रधानमंत्री नरेंद्र मोदी अद्य मध्यप्रदेशस्य झाबुआ-स्थले 300,700,कोटितः अपि अधिकमुद्रायुताः विकासपरियोजनाः समारभेत। युगपदेव सः स्वामित्वयोजनायाः लाभार्थिभ्यः 75,000,000 अधिकाराभिलेखान् अपि वितरेत्। गृहमन्त्री अमित शाहः कर्णाटकराज्यस्य मैसूरुस्थले अद्य भाजपेति समितेः समूहे सहभागितां समाचरेत्। दलस्य कार्यकर्तृभ्यः लोकसभा निर्वाचने विजयमन्त्रं च प्रदद्यात् असौ तत्र। हरियाणा राज्यस्य 7 जनपदेषु आगामि दिनत्रयं यावत् चलभाचपरा अन्तर्जालसेवा अवरुद्धा। फेब्रुवरी मासस्य 13 दिनाङ्के कृषकाणां दिल्ली चलो इत्याख्यं प्रदर्शनमुद्दिश्य गृहीतः एष निर्णयः। तावत् दिल्ली गमनपरेषु सकलेषु मार्गेषु सुदृढा कृता अस्ति सुरक्षाव्यवस्था। पाकिस्ताने इमरान खान दलसमर्थिताः प्रत्याशिनः प्रशासनसङ्घटनार्थं दृढं विश्वासं प्रस्तुतवन्तः। अन्तिमपरिणामं यावत् शान्तिपूर्णरीत्या प्रदर्शनस्य कृतः तावत् अनुरोधः। अथ क्रीडावार्तासु अन्ताराष्ट्रिय क्रिकेट परिषदः अंडर-19 इति नवदशायुर्वर्गीय विश्वचषक प्रतियोगितायां भारत ऑस्ट्रेलिया दलयोः मध्ये भवेत्। अद्य निर्णायकचक्रीया स्पर्धा। पञ्चधा विजयं प्राप्तवत् भारतं पुनः एकवारं विजयार्जनमनसा एव अवतरेत् क्रीडाङ्गणे। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमन्त्री नरेंद्र मोदी अद्य मध्यप्रदेशस्य झाबुआ स्थले प्रायः 300,700 कोटि व्यययुतानां निर्मास्यमानानाम् अनेकासां विकासपरियोजनानां समारम्भं कुर्यात्। अत्र झाबुआवासिभ्यः जनजातीयसमुदायेभ्यः अपि अनेकाः योजनाः समाहिताः सन्ति। युगपदेव प्रधानमंत्री आहारानुदानयोजनायाः अन्तर्गतं प्रायः 2 लाख महिलालाभार्थिभ्यः आहारानुदानस्य मासिकदेयराशिमपि वितरेत्। एतस्याः योजनायाः अन्तर्गतं मध्यप्रदेशस्य विभिन्नाभ्यः विशेषवञ्चितजनजातीयमहिलाभ्यः पौष्टिकाहारं प्रापयितुं प्रतिमासं 1500 रूप्यकाणि प्रदास्यन्ते। अत्रान्तरे प्रधानमंत्री स्वामित्वयोजनायाः लाभार्थिभ्यः भूयोपि सार्धैकलक्षसङ्ख्याकान् अधिकाराभिलेखान् वितरिष्यति। तावत् नरेंद्र मोदी प्रधानमंत्री आदर्शग्रामयोजना इत्येतस्याः अन्तर्गतं ग्रामाणां विकासार्थमपि निर्धारितं सहायताराशिं प्रदास्यति। प्रधानमंत्री झाबुआ-स्थले एव सीएम राइड स्कूल इति विद्यालयस्य शिलान्यासम् अपि समाचरेत्। अथ जलापूर्तिव्यवस्थाम् उद्दिश्य तलवाड़ा परियोजनायाः अथ रेलस्थात्रस्य पुनर्विकासाय आधारशिलाम् अपि स्थापयेत्। असौ मध्यप्रदेशे अनेकाः मार्गविकासपरियोजनाः समेत्य अन्येषाम् अपशिष्टविद्युत्स्थात्रपराणां विकासोपक्रमाणामपि लोकार्पणं शिलान्यासं च विदध्यात्। केन्द्रीय गृहमन्त्री अमित शाहः अद्य कर्णाटकयात्रायां गच्छेत्। तत्र अमित शाहः सर्वादौ मैसूरुस्थलस्य चामुण्डेश्वरी मन्दिरे पूजां समाचरेत्। ततः अनन्तरं सुत्तूरु जाथरा महोत्सवस्य अथ थेर्थयायरा गेस्ट हाउस इत्येतस्य भवनस्य अपि उद्घाटनमसौ कुर्यात्। गृहमन्त्रिणः अमित शाहस्य एषा कर्णाटकयात्रा आगामि लोकसभा निर्वाचनमालक्ष्य अतीव महत्त्वपूर्णा भवेत्। अमित शाहः तत्र भाजपा सदस्यैः समं समुपवेशनं समाचर्य आगामि निर्वाचनरणनीतिनिर्माणे अपि चर्चां कुर्यात्। प्रधानमंत्री नरेंद्र मोदी दृश्यश्रव्यतंत्र प्रणालिकया विकसित भारत विकसित गुजरात इत्याख्यं कार्यक्रमं ह्यः सम्बोधितवान्। गुजरातस्य 82 विधानसभाक्षेत्रेभ्यः लक्षशः जनाः दृश्यश्रव्यतंत्र प्रणालिकया एतस्मिन् कार्यक्रमे तावत् सम्मिलिताः अभवन्। अत्र प्रधानमंत्री आवास योजनां समेत्य अन्यासाम् अनेक परियोजनानां सहस्रशः लाभार्थिभ्यः तत्र उपस्थिताः आसन्। प्रधानमंत्री आवास योजनान्तर्गतानां गुजरातराज्ये निर्मितानां 63,000 गृहाणाम् उद्घाटनं शिलान्यासमपि कृतवान्। विकसित भारत विकसित गुजरात इत्याख्ये कार्यक्रमे प्रधानमंत्री अवदत् यत् प्रशासनं सर्वेभ्यः दृढच्छदं प्रदातुं द्रुतगत्या कार्यं साधयदस्ति। तेन उक्तं यत् अस्मदीयं प्रशासनं स्वगृहयोजनासु नूतनानाम् आधुनिकानां च प्रविधीनाम् उपयोगेन शीघ्रतरगत्या गृहनिर्माणं कुर्वदस्ति इति। तावत् विकसित भारतस्य निर्माणम् अद्य देशस्य संकल्पः जातः इत्यपि प्रधानमन्त्रिणा निगदितम्। प्रधानमन्त्री निर्धनान्, योजनान्, कृषकान्, महिलाः च
विकसितभारतस्य चतुस्तम्भत्वेन वर्णितवान्। गरीब, युवा, हमारे देश का अन्नदाता, हमारा किसान, हमारी मातृशक्ति, हमारी नारी बहनें, ये विकसित भारत के आधार स्तंभ है। इसलिए इनका सशक्तिकरण हमारी प्रतिबद्धता है। और जब मैं गरीब की बात करता हूं तो उसमें हर समाज के परिवार आते हैं। ये घर मिल रहे हैं तो उसमें हर जाति के गरीब परिवार है। मुफ्त राशन मिल रहा है तो हर जाति के लाभार्थी को मिल रहा है। मुफ्त इलाज मिल रहा है तो हर जाति के गरीब लाभार्थी को मिल रहा है। सस्ती खाद मिल रही है तो हर जाति के किसान को मिल रही है। पीएम किसान सम्मान निधि हर जाति के किसान को मिल रही है। गृहमंत्री अमित शाह ह्यः राममन्दिरस्य अयोध्याधाम्नि पुनः स्थापना विषयम् आश्रित्य प्रवृत्तायां चर्चायां लोकसभां सम्बोधितवान्। सः उक्तवान् यत् रामं रामचरितमानसनामानं ग्रन्थं च विना देशस्य कल्पना अपि न भवितुमर्हति इति। रामस्य चरित्रं नाम जीवनचरितमेव वस्तुतः देशस्य जनेभ्यः आत्मस्वरूपमात्रम् इति। राम का जीवन ही अपने आप में परिपूर्ण। बचपन में ही शिक्षा संस्थानों की रक्षा के लिए विश्वामित्र के वहां रावणों का वध किया, अहल्या को सम्मान दिया, मां सबरी को गले लगाकर इस देश के गिरिजन और पिछड़े लोगों को गले लगाने का काम किया, महिलाओं का सम्मान किया और गिलहरी, गिद्ध, वानर, रींछ, वनवासी सबको जोड़कर सत्य पर सत्य की विजय का झंडा श्री राम ने फहराया। गृहमंत्री अत्र इतोपि अवदत् यत् एतदुदाहरणं भविष्यकालार्थं भवेत् यत् कथं कश्चन देशः स्वीय बहुसंख्यकसमाजस्य धार्मिकाणां विश्वासानां पूर्तये एतावद्भ्यः वर्षेभ्यः धैर्यं धृतवान् इति। राष्ट्रपतिपदासीना द्रौपदी मुर्मु ह्यः नवदिल्ल्याम् आदिमहोत्सवस्य उद्घाटनं कृतवती। मेजर ध्यानचंद इत्याख्ये राष्ट्रियक्रीडाङ्गणे आयोज्यमानः एषः महोत्सवः फेब्रुवरी मासस्य 18 दिनाङ्कं यावत् प्रचलिष्यति। एतस्मिन् उत्सवे तावत् वनवासिरिक्थस्य समृद्धा विविधता प्रदर्श्येत। आदिमहोत्सवे वनवासिकला, हस्तशिल्प, प्राकृतिकोत्पादानां, वनवासिसम्बद्धानां स्वादिव्यञ्जनानां च 300तः अधिकानि पटलानि स्थापितानि सन्ति। एतस्मिन् अवसरे राष्ट्रपतिः वनवासिसमुदायार्थम् उद्यमनिधिमपि प्रारभत, येन वनवासिसमुदायस्य उद्यमशीलतां प्रतिगन्तुं साहाय्यं भविष्यति। हरियाणा राज्यस्य 7 जनपदेषु आगामि दिनत्रयं यावत् चलभाषपरा अन्तर्जालसेवा अवरुद्धा अस्ति। ध्येयास्पदमस्ति यत् फेब्रुवरी मासस्य 13 दिनाङ्के कृषकाणां दिल्ली चलो इत्याख्यं प्रदर्शनमुद्दिश्य एषः निर्णयः गृहीतः अस्ति। अत्रान्तरे तावत् दिल्लीगमनपरेषु सकलेषु अपि मार्गेषु सुरक्षा व्यवस्था सुदृढा कृता अस्ति। ह्यः संसदः वित्तसत्रस्य अन्तिमः दिवसः अनुष्ठितं गतः। ऐतिहासिकस्य राममन्दिरस्य निर्माणं, तत्र प्राणप्रतिष्ठाकार्यक्रमं च आश्रित्य 93अधिकैकशतसङ्ख्याकस्य नियमस्य अन्तर्गतं लोकसभायां चर्चासत्रम् अनुष्ठितम् अभवत्, यत्र भाजपादलीयः वरिष्ठः सांसदः सत्यपालसिंहः प्रत्यपादयत् यत् भगवान् श्रीरामः अस्मभ्यं प्रेरणामूलत्वं भजते इति। ह्यः तावत् राज्यसभायां प्रशासनेन आनीतस्य श्वेतपत्रस्य विषये चर्चायां भागं भजमानः भाजपादलीयः सांसदः सुशीलमोदी उक्तवान् यत् यूपीए इत्यस्य 10 वर्षाणां प्रशासनावधिः वस्तुतः भ्रष्टाचारपरः आसीत् इति। सः आक्षेपत् यत् एतस्मादेव कारणात् कांग्रेसदलस्य बहवः मन्त्रिणः कारागारम् अपि गन्तुं विवशायिताः भूताः इति। सुशीलमोदिना उक्तं यत् नरसिंहरावः यत् आर्थिकपरिवर्तनं कृतवान् तत्सर्वं कांग्रेसदलम् अग्रे सारयितुं न कथमपि शक्तवत् इति। सद्यः एव भारतरत्नेन अलङ्क्रियमाणस्य चौधरी चरणसिंहस्य विषये ह्यः राज्यसभायाः अध्यक्षस्य जगदीप धनखडस्य कांग्रेसदलाध्यक्षस्य मल्लिकार्जुन खड़गे इत्येतस्य च मध्ये वाचावाचिः अभवत्। अत्र क्रमे राज्यसभाध्यक्षः जगदीप धनखड इत्यसौ एतावान् क्रुद्धः अभवत् यत् चौधरी चरणसिंहस्य अपमानं न सहेम वयम् इति अपि असौ उक्तवान्। एतस्मिन् अवधौ राज्यसभायां बहुकोलाहलः, विरोधोद्घोषः च दरीदृष्टः।
राज्यसभायां राष्ट्रियलोकतान्त्रिकदलस्य प्रमुखः जयन्त चौधरी इत्येषः चौधरी चरण सिंह इत्येतस्मै भारतरत्नप्रदानपरां घोषणामुद्दिश्य प्रसन्नताम् अभिव्यक्तवान्। तेन उक्तं यत् वर्तमानप्रशासनस्य कार्यशैल्यां वस्तुतः चौधरी चरणसिंहस्य कार्यशैली अनुकृता दृश्यते। आदौ केन्द्रप्रशासनं प्रति कृतज्ञतां प्रकटयन् असौ अवदत् यत् भूमिगत वास्तविकताम् अवगम्य शासनसञ्चालनं भावत्कम् इति नूनं प्रशंसार्हम्। केन्द्रीय मंत्री अनुराग सिंह ठाकुरः युतकं धृत्वा शनिवासरे संसद्भवनं प्राप्तवान्, यत्र नमो हैट्रिक अर्थात् नमो अजस्रं तृतीयवारम् इत्येवं लिखितमासीत्। मोदी प्रशासनस्य द्वितीय कार्यकालस्य अन्तिमवित्तसत्रस्य अन्तिमे दिने संसद्भवनं प्राप्तः केन्द्रीय मंत्री अनुराग सिंह ठाकुरः निरन्तरं तृतीयवारं केन्द्रे मोदी प्रशासनस्य निर्माणं भवेत् इति सविश्वासम् अवदत्। तेन उक्तं यत् एतस्मिन् क्रमे 400 आसनानि विजित्य मोदी भारतं विश्वस्य तृतीयं बृहत्तमार्थव्यवस्थारूपत्वं प्रापयिष्यति। तेन उक्तं यत् देशस्य गौरवं सम्माननं च अधिकं वर्धयेत् मोदी प्रशासनम् इति। केन्द्रीयमन्त्री अनुराग ठाकुरः एतदपि अवदत् यत् भारतीय जनता पार्टी इति देशे एकमेव दलं येन स्वप्रतिज्ञावचनं सर्वथा पूरितमस्ति। केन्द्रीयमन्त्री उक्तवान् यत् वयं 70-300तमम् अनुच्छेदम् अपसारितवन्तः, अयोध्यायां भव्यं दिव्यं चिरप्रतीक्षितं च राममन्दिरं निर्मितवन्तः। वस्तुतः समग्रमपि कार्यं प्रशासनिकं देशस्य प्रतिजनं यावत् गमिष्यति, ततः च भगवतः रामस्य आशीर्वादः अस्माभिः अनारतं प्राप्तः स्यात् इति। पाकिस्ताने आयोजिते निर्वाचने इमरान खान दलेन तहरीक-ए-इंसाफ इत्येतेन प्रचण्ड बहुमतम् अवाप्तम्। अत्रान्तरे इमरान खान दल समर्थिताः प्रत्याशिनः प्रशासनसङ्घटनार्थं दृढं विश्वासं प्रस्तुतवन्तः। तावत् दलेन अन्तिमपरिणामं यावत् शान्तिपूर्णरीत्या प्रदर्शनस्य अपि अनुरोधः तत्र कृतः अस्ति। अन्ताराष्ट्रीय क्रिकेट परिषदः अंडर 19 इति नवदशायुर्वर्गीय विश्वचषक प्रतियोगितायां भारत ऑस्ट्रेलिया दलयोः मध्ये अद्य निर्णायकचक्रीया स्पर्धा भवेत्। दक्षिण अफ्रीका देशस्य बेनोनी क्रीडाङ्गणे भारतीय समयानुसारं मध्याह्ने 1:30 एषा क्रीडा खेलिष्यते। तावत् 5 विजयं प्राप्तवत् भारतीयं दलं पुनः एकवारं विजयार्जनमनसा एव क्रीडाङ्गणे अवतरिष्यति। प्रियदर्शकाः, वार्तावल्याः प्रसारणम् अद्य भवन्तः प्रातः 7:30 द्रष्टुं शक्नुयुः इति वयं स्मारयामः। तपो मानसमुच्यते। स्वामी भक्ति सिद्धांत सरस्वती ठाकुर प्रभुपादः भक्ति वेदांत संप्रदायस्य प्रतिष्ठितः आचार्यः, आध्यात्मिक गुरुः, भक्ति प्रचारकश्च, यस्य जीवनं समर्पितमासीत् श्री कृष्ण भक्ति द्वारा लोक कल्याणाय। I consider Sanskrit as a very divine language, so I always try to understand the meaning of every stotras I sing, and I clear the pronunciations with somebody who is very knowledgeable about that. अधुना एतत् वार्ता संस्करणं सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।